रुद्राभरणं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि आचमनीयं समर्पयामि ताम्बूलं ताम्बूलं श्रीफणीशकर्पूरेर्नागवल्लीगणैर्यजनं मुक्ताचूर्णेन संयुक्तं ताम्बूलं प्रतिगृह्यतां महागणाधिपतये नमः ताम्बूलं समर्पयामि ताम्बूलतिर्पणान्तरं सुधा आचमनीयं समर्पयामि नीराजनम् ओम अघोरेभ्यो रघोरेभ्यो घोरघोरद्रेभ्यः सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः महागणाधिपतये नमः कर्पूरनीराजनं दर्शयामि नीराजनान्तरं शुद्ध आचमनीयं समर्पयामि नमः पार्वतीपतये हर हर महादेव शंकर मंत्रपुष्पं ओम सुमुखस्य गणन्तस्य कमलो गणकन्नकः लम्बोदरस्य गणो विघ्नराजो गणाधिपः